दशकं 93 सान्द्रारागं बन्धुस्नेहं विजह्यां तव हि करुणया त्वय्युपावेशितात्मा बन्धुस्नेहं विजह्यां तव हि करुणया त्वय्युपावेशितात्मा सर्वं त्यक्त्वा चरेयं सकलमपि जगद्वीक्ष्य मायाविलासं सर्वं त्यक्त्वा चरेयं सकलमपि जगद्वीक्ष्य मायाविलासं नानात्वात् भ्रान्तिजन्यात् सति खलु गुणदोषावबोधे विधिर्वा नानात्वात् भ्रान्तिजन्यात् सति खलु गुणदोषावबोधे विधिर्वा व्यासेतो वा कथं तौ त्वयि निहितमतेः वीतवैषम्यबुद्धेः व्यासेदो वा कथं तौ त्वयि निहितमतेः वीतवैषम्यबुद्धेः बन्धुस्नेहं विजह्यां तव हि करुणया त्वय्युपावेशितात्मा सर्वं त्यक्त्वा चरेयं सकलमपि जगद्वीक्ष्य मायाविलासं नानात्वात् भ्रान्तिजन्यात् सति खलु गुणदोषावबोधे विधिर्वा व्यासेदो वा कथं तौ त्वयि निहितमतेः वीतवैषम्यबुद्धेः क्षुतृष्णालोपमात्रे सततकृतधियो जन्तवः सन्त्यनन्ताः क्षुतृष्णालोपमात्रे सततकृतधियो जन्तवः सन्त्यनन्ताः तेभ्यो विज्ञानवत्वात् पुरुषैः वरस्तज्जनिर्दुर्लभैव तेभ्यो विज्ञानवत्वात् पुरुषैः वरस्तज्जनिर्दुर्लभैव तत्राप्यात्मात्मनः स्यात् सुहृदपि च रिपुः यस्त्वयिन्यस्तचेताः तत्राप्यात्मनः स्यात् सुहृदपि च रिपुः यस्त्वयिन्यस्तचेताः तापोच्चित्ते उपायं स्मरति स हि सुहृत् स्वात्मवैरी ततोऽन्यः तापोच्चित्तेरुपायं स्मरति स हि सुहृत् स्वात्मवैरी ततोऽन्यः क्षुतृष्णालोपमात्रे सततकृतधियो जन्तवः सन्त्यनन्ताः तेभ्यो विज्ञानवत्वात् पुरुषैः वरस्तज्जनिर्दुर्लभैव तत्राप्यात्मात्मनः स्यात् सुहृदपि च रिपुः यस्त्वयिन्यस्तचेताः तापोच्चित्तेरुपायं स्मरति स हि सुहृत् स्वात्मवैरी ततोऽन्यः त्वत्कारुण्ये प्रवृत्ते कैव न हि गुरुर्लोकवृत्ते विभूमन् त्वत्कारुण्ये प्रवृत्ते कैव न हि गुरुर्लोकवृत्ते विभूमन् सर्वाक्रान्तापि भूमिर्न हि चलति ततः सक्षमां शिक्षयेयं सर्वाक्रान्तापि भूमिर्न हि चलति ततः सक्षमां शिक्षयेयं गृह्णीयाम् ईश तत्तत् विषयपरिचयेऽप्यप्रसक्तिं समीरात् गृह्णीयाम् ईश तत्तत् विषयपरिचयेऽप्यप्रसक्तिं समीरात् व्याप्तत्वं चात्मनो मे गगनगुरुवशात् भातु निर्लेपता च व्याप्तत्वं चात्मनो मे गगनगुरुवशात् भातु निर्लेपता च त्वत्कारुण्ये प्रवृत्ते कैव न हि गुरुर्लोकवृत्ते विभूमन् सर्वाक्रान्तापि भूमिर्न हि चलति ततः सक्षमां शिक्षयेयं गृह्णीयाम् ईश तत्तत् विषयपरिचयेऽप्यप्रसक्तिं समीरात् व्याप्तत्वं चात्मनो मे गगनगुरुवशात् भातु निर्लेपता च स्वच्छस्यां पावनोऽहं मधुरौदगवत्वन्निवन्मास्म गृह्णां स्वच्छस्यां पावनोऽहं मधुरौदगवत्वन्निवन्मास्म गृह्णां सर्वान्नीनोऽपि दोषं तरुषु तमिव मां सर्वभूतेष्वेयां सर्वान्नीनोऽपि दोषं तरुषु तमिव मां सर्वभूतेष्वेयां पुष्टिर्नष्टिः कलानां शशिनैव तनोः नात्मनोऽस्तीति विद्यां पुष्टिर्नष्टिः कलानां शशिनैव तनोस्नात्मनोऽस्तीति विद्यां तोयादिव्यस्तमार्ताण्डवदपि च तनुष्वेकतां त्वत्प्रसादात् तोयादिव्यस्तमार्ताण्डवदपि च तनुष्वेकतां त्वत्प्रसादात् स्वच्छस्यां पावनोऽहं मधुरौदगवत्वन्निवन्मास्म गृह्णां सर्वान्नीनोऽपि दोषं तरुषु तमिव मां सर्वभूतेष्वेयां
पुष्टिर्नष्टिः कलानां शशिनैव तनोः नात्मनोऽस्तीति विद्यां तोयादिव्यस्तमार्ताण्डवदपि च तनुष्वेगतां त्वत्प्रसादात् स्नेहाद्व्यादास्तपुत्रप्रणयमृतकपोतायितो मास्मभुवं स्नेहाद्व्यादास्तपुत्रप्रणयमृतकपोतायितो मास्मभुवं प्राप्तं प्राश्नन् सखेय क्षुदमपि सैवत् सिन्धुवत्स्यामगाधः प्राप्तं प्राश्नन् सखेय क्षुदमपि सैवत् सिन्धुवत्स्यामगाधः मापप्तं योषिदादौ शिखिनिशलभवत् भृङ्गवत्सारभागी मापप्तं योषिदादौ शिखिनिशलभवत् भृङ्गवत्सारभागी भूयासं किन्तु तद्वद्धनचयन वशाद्माहमीश प्रणेशं भूयासं किन्तु तद्वद्धनचयनवशात् माहमीश प्रणेशं स्नेहाद्व्यादास्तपुत्रप्रणयमृतकपोतायितो मास्मभुवं प्राप्तं प्राश्नन् सहेय क्षुदमपि शैवत् सिन्धुवत्स्यामगाधः मापप्तं योषिदादौ शिखिनिशलभवत् भृङ्गवत्सारभागी भूयासं किन्तु तद्वद्धनचयनवशात् माहमीश प्रणेशं मा बध्यासं तरुण्या गजैव वशया नार्जयेयं धनौघं मा बध्यासं तरुण्या गजैव वशया नार्जयेयं धनौघं हर्तान्यस्तं हिमाद्वी हरैव मृगवन् मामुहं ग्राम्यगीतैः हस्तान्यस्तं हिमाद्वी हरैव मृगवन् मामुहं ग्राम्यगीतैः नात्यासज्जेय भोज्ये जशैव बलिशे पिङ्गलावन्निराशः नात्यासज्जेय भोज्ये जशैव बलिशे पिङ्गलावन्निराशः सुभ्यां भर्तव्ययोगात् कुररैव विभो सामिशोऽन्यैर्न हन्यै सुप्यां भर्तव्ययोगात् कुररैव विभो सामिशोऽन्यैर्न हन्यै मा बध्यासं तरुण्या गजैव वशया नार्जयेयं धनौघं हर्तान्यस्तं हिमाद्वी हरैव मृगवन् मामुहं ग्राम्यगीतैः नात्यासज्जेय भोज्ये जशैव बलिशे पिङ्गलावन्निराशः सुभ्यां भर्तव्ययोगात् कुररैव विभो सामिशोऽन्यैर्न हन्यै वर्तेयत्यक्तमानः सुखमतिशिशुवन् निस्सहायश्चरेयं वर्तेयत्यक्तमानः सुखमतिशिशुवन् निस्सहायश्चरेयं कन्यायारेकशेषो बलयैव विभो वर्जितान्योन्यघोषः कन्यायारेकशेषो बलयैव विभो वर्जितान्योन्यघोषः त्वच्चित्तो नावबुद्ध्यै परमिषु कृदिव क्ष्माभृदायानघोषं त्वच्चित्तो नावबुद्ध्यै परमिषु कृदिव क्ष्माभृदायानघोषं गेहेष्वन्यप्रणीतेष्वहिरिव निवसान् युन्दुरोर्मन्दिरेषु गेहेष्वन्यप्रणीतेष्वहिरिव निवसान् युन्दुरोर्मन्दिरेषु वर्तेयत्यक्तमानः सुखमतिशिशुवन् निस्सहायश्चरेयं कन्यायारेकशेषो बलयैव विभो वर्जितान्योन्यघोषः त्वच्चित्तो नावबुद्ध्यै परमिषु कृदिव क्ष्माभृदायानघोषं गेहेष्वन्यप्रणीतेष्वहिरिव निवसान् युन्दुरोर्मन्दिरेषु त्वय्येव त्वत्कृतं त्वं क्षपयसि जगदित्यूर्णनाभात् प्रतीयां त्वय्येव त्वत्कृतं त्वं क्षपयसि जगदित्यूर्णनाभात् प्रतीयां त्वच्चिन्ता त्वत्स्वरूपं कुरुतैव दृढं शिक्षये पेशकारात् त्वच्चिन्ता त्वत्स्वरूपं कुरुतैति दृढं शिक्षये पेशकारात् विड्भस्मात्मा च देहो भवति गुरुवरो यो विवेकं विरक्तिं विड्भस्मात्मा च देहो भवति गुरुवरो यो विवेकं विरक्तिं दत्ते संचिन्त्यमानो मम तु बहुरुजा भीटितोऽयं विशेषात् दत्ते संचिन्त्यमानो
मम तु बहुरुजा पीडितोऽयं विशेषात् त्वय्येव त्वत्कृतं त्वं क्षपयसि जगदित्यूर्णनाभात् प्रतीयां त्वच्चिन्ता त्वत्स्वरूपं कुरुतैव दृढं शिक्षये पेशकारात् विड्भस्मात्मा च देहो भवति गुरुवरो यो विवेकं विरक्तिं दत्ते संचिन्त्यमानो मम तु बहुरुजा पीडितोऽयं विशेषात् हि मे देहमोहं त्यज पवनपुराधीश यत्प्रेम हेतोः हि मे देहमोहं त्यज पवनपुराधीश यत्प्रेम हेतोः गेहे वित्ते कळत्रादिषु च विवशिताः त्वत्पदं विस्मरन्ति गेहे वित्ते कळत्रादिषु च विवशिताः त्वत्पदं विस्मरन्ति सोऽयं वह्नेः सुनो वा परमिह परतः साम्प्रतं चाक्षिकर्ण सोऽयं वह्नेः सुनो वा परमिह परतः साम्प्रतं चाक्षिकर्ण त्वग्जिह्वाद्या विकर्षन्ति अवशमतैतः कोऽपि न त्वत्पदाब्जे त्वग्जिह्वाद्या विकर्षन्ति अवशमतैतः कोऽपि न त्वत्पदाब्जे हि मे देहमोहं त्यज पवनपुराधीश यत्प्रेम हेतोः गेहे वित्ते कळत्रादिषु च विवशिताः त्वत्पदं विस्मरन्ति सोऽयं वह्नेः सुनो वा परमिह परतः साम्प्रतं चाक्षिकर्ण त्वग्जिह्वाद्या विकर्षन्ति अवशमतैतः कोऽपि न त्वत्पदाब्जे दुर्वारो देहमोहो यदि पुनरधुना तर्हि निःशेषरोगान् दुर्वारो देहमोहो यदि पुनरधुना तर्हि निःशेषरोगान् हृत्वा भक्तिं त्रडिष्टां कुरु तव पदपङ्केरुहे पङ्कजाक्ष हृत्वा भक्तिं द्रडिष्टां कुरु तव पदपङ्केरुहे पङ्कजाक्ष नूनं नाना भवान्ते समधिगतमिमं मुक्तितं विप्रदेहं नूनं नाना भवान्ते समधिगतमिमं मुक्तितं विप्रदेहं क्षुद्रे हा हन्त मामा क्षिपविषयरसे पाहि मां मारुतेश क्षुद्रे हा हन्त मामा क्षिपविषयरसे पाहि मां मारुतेश दुर्वारो देहमोहो यदि पुनरधुना तर्हि निःशेषरोगान् हृत्वा भक्तिं द्रडिष्टां कुरु तव पदपङ्केरुहे पङ्कजाक्ष नूनं नाना भवन्ते समधिगतमिमं मुक्तिदं विप्रदेहं क्षुद्रे हन्त मामा क्षिपविषयरसे पाहि मां मारुतेश श्रीहरये नमः।